पुरुष सूक्तम ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभूमिं विश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषा नः यदन्येनातिरोहति एतावानस्य महिमा अतोज्यायातुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्द्वबुधैर्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् यक्रामद शासनानशने अपि तस्माद्विराड जायत विराडो हरिपुरुषः सजातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषाः देवायज्ञमतन्वता वसन्तो अस्याभियाज्यम् ग्रीष्म इद्म शरद्रविः सप्तास्यासन् परिदयः त्रिसप्तसमिदः कृताः देवायज्ञन्तन्वानाः अवध्रन् पुरुषम् पशुम् संयज्ञम् बहिः प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त राज्यार्षयश्च ये तस्माद्यज्ञा सर्वभूतः संवृतम् वृषराज्यम् पशोगस्तावृश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः ऋषसानि जग्निरे छन्दागन्ति जग्निरे तस्माद् यस्तस्मादजायत तस्मादश्वा अजायन्त ये के चोभयादतः गावो अजग्निरे तस्माद् तस्माज्जाता जावयः यत्पुरुषम् यदरुः कतिराव्यकल्पयन् मुखम् किमस्य कौ बाहो का गोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यकृतः ओरो तदस्य यद्वैश्यः पद्भ्यागम् शोद्रोहजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्यामो मेर्दिशश्रोत्राद् तदा लोकागम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वा विवदन्यदास्ते पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशक्तरस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानः सचन्द्रे यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो नारायणाय अद्यः सम्बोध पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधत् रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् नमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेदसः यो देवेभ्य आरभति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः न
नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् दश देवा सन्वशे हरीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यासम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् ॐ शान्तिः शान्तिः शान्तिः।